कंसोतनारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीनहृदयस्य हि कान्दिनेयम् आहूय कार्मुकमकच्छलतो भवन्तम् आनेतुमेन महिमो न दहिनाथशायिन् अक्रूरयेष भवदङ्घ्रिपरशिराय त्वद्दर्शनाक्षममनाक्षितिपालभीत्या तस्याग्नयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरम्भभाराम् सोऽयं रथेन सुकृती भवतो निवासम् गच्छन्मनोरथगणां सैधार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसम् प्रक्ष्यामि किंचिदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु मां क्वनुवीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूयः क्रमादभिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाता एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्रा गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद्ददर्श पशुदोहविलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तम् सायन्तनाप्लवविशेषविविक्तगात्रो द्वौपीतनीलरुचिराम्बरलोभनीयो नातिप्रपञ्चधृतभूषणचारुवेषो मन्दस्मितार्धवदनौ स युवां ददर्श दूराद्रता समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिर कुशलानुयोगी पाणिं प्रगृह्य सबलोत गृहं निनेता नन्देन साकमवितारदरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्ता गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्राग्रहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलिम्बत इति प्रमुदाभिरुच्चैः आशाङ्कितो निशिमरुत्पुरनाथपायः आशाङ्कितो निशिपरुत्पुरनाथपायः कंसोतनारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीनहृदयस्य हि कान्दिनेयम् आहूय कार्मुकमकच्छलतो भवन्तम् आनेतुमेन महिमो न दहिनाथशायिन् अक्रूरये